संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 21 योगामृतार्थशास्त्रे दक्ष मुद्गल संवादे पारायण वर्णनम. श्री गणेशाय नमः. सूत उवाच अथ कामयुतां यत् पुराणश्रवणे फलं कथयामि समासेन सर्वसिद्धिप्रदायकम्. अत्रिगोत्रोद्भवः कश्चिद् विप्रः सर्वार्थकोविदः त्यक्त्वा स्वधर्मजं कर्म पापकर्मपरोऽभवत्. तं ज्ञात्वा पितरौ तस्य दुःखयुक्तौ बभूवतुः. सुशीला सुमुखौ नाम्ना सुमन्तिं वीक्ष्य दुर्मतिं सुमन्तिं वीक्ष्य पुत्रं तौ शिष्ययन्तो निरन्तरं. सतयोर्वचनं दुष्टो तचकार कदाचन. ततस्तौ दुःखसंयुक्तौ स्थितौ स्वस्याश्रमे कदा. साक्षात् मुनिवरस्तत्र भरद्वाजः समाययौ. सम्पूज्य मुनिशार्दूलं दुःखवन्तावपृच्छतां पुत्रं सुशीलं कर्तारमुपायं सुखदायकं. ततः स करुणाविष्टस्तौ जगादमहामतिः. पुत्रस्ते मौद्गलं श्रुत्वा सुशीलोऽयं भविष्यति. एवमुक्त्वा ययौ स्थानं भारद्वाजो महामुनिः. सुमुखः पुत्रसंयुक्तः स्त्रियान्त्रीं प्रजगामः. तं प्रणम्य महाभागं योगीन्द्रं योगदायकं. प्रपच्छ मौद्गलं कुत्र लभ्यते तद्वदस्व मे. तस्य तद्वचनं श्रुत्वा हर्षयुक्तो महामुनिः अत्रिसम्मान्य विप्रेशं जगादवचनं हितम्. अत्रिरुवाच मा चिन्तां कुरु पुत्र त्वं स्थीयतामाश्रमे मम. पारायणं करिष्यामि भाद्रमासेऽहमादरात्. तत्र त्वं मौद्गलं श्रुत्वा गच्छ पश्चात् स्वमाश्रमं. तथेति सुमुखी हर्षात् तं प्रणम्य चकारः. अथ स्वल्पेन कालेन भाद्रनामासमाययौ. मासो मुनिगणास्तत्र श्रवणार्थं समाययुः. क्षत्रियान् वैश्यकान् शूद्रांस्तान् दृष्ट्वा हर्षसंयुतः सुमुखो विधिवत् तत्र शुश्रुवे विधसंयुतः. उपोषणपरो भूत्वा पञ्चम्यां ब्राह्मणैः सह चकार पारणं सोऽपि भक्तियुक्तेन चेतसा. ततस्तस्य सुतः सोऽपि सुमतिः शीलसंयुतः बभूव धर्मसंयुक्तः स्वाचारस्थो महामतिः. तद्दृष्ट्वा परमाश्चर्यं सस्त्रीकं पुत्रसंयुतः गणेशभजने सक्तो योगिवन्द्यो बभूवः. अन्ते गणेश्वरं प्राप्य ब्रह्मीभूतो भवद्विजः. एतत्ते कथितं विप्र शृण्वन्यश्चित्रमुत्तमं. तत्र पारायणे कश्चिद् वृषभो दुःखसंयुतः अशक्तत्वात् स्थितो दूरं शुश्रवे किञ्चिदादरात्. ममार तत्र तं नेतुं गाणपत्यः समाययुः. तान् दृष्ट्वा विस्मितः सर्वे प्रपञ्चुः परिपूज्य वै. विप्राद्या ऊचुः केन पुण्येन युष्माभिर्वृषभो नियते मराः. वदन्तु गाणपवराः स्वानन्दे चित्रमुत्तमं. गणेशा ऊचुः अयं भवत्सन्निधाने पतितो दुःखसंयुतः. शुश्रावमौद्गलं पारायणमेव महर्षयः. मध्ये ममार दुःखेन पीडितोऽतितरां वृषः. अधुना ब्रह्मभूतं तं करिष्यामो न संशयः.
मौद्गलस्य पदं श्रुत्वा लोकस्थश्चेन मृतो भवेत् न तस्य पुनरावृत्तिर्भविष्यति न संशयः। तेषां तद्वचनं श्रुत्वा हर्षयुक्ता महर्षयः प्रपच्छुस्तान् पुनश्चित्रं संशयेन समन्वितः। विप्राकृजुः अयं वृषभयोनिस्थो वयं मानवदेहजाः अस्माभिः कथितं सर्वं ज्ञायते वृषभेण न। वृषभेण यदुक्तं तद्वचनं मानवैः कदा ज्ञायते न विशेषेण योगिभिन्न प्रभावतः। अयं वृषभयोनिस्थः परं पारायणं कथं श्रुत्वा स तस्य माहात्म्यं फलभोक्ता भवेत् पराः। गणेशाऊचुः श्रवणं वृषभेणैव कृतं ज्ञानविवर्जितम् अन्नच्छब्दप्रमातृत्वं श्रद्धाहीनेन निश्चितं ज्ञानतो वापि यया वह्निकणो दहेत् सम्पृष्टश्चेन्महाभागा मौद्गलं तु तथा स्मृतं। योगामृतमयं पूर्णं मौद्गलं सर्वसम्मतं सर्वसिद्धिप्रदं प्रोक्तं ब्रह्मीभूतकरं तथा। एवमुक्त्वा ययुः सर्वे गणेशा गणपालयं वृषभं गुह्यते चित्रं ब्रह्मणा विस्मिता जगुः। एवं मौद्गलजं चित्रं माहात्म्यं मुनिसत्तम तस्य प्रभावजं तेजो वर्णितुं कः क्षमो भवेत्। ओमिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगामृतार्थशास्त्रे दक्षमुद्गलसंवादे पारायणवर्णनं नामैकविंशतितमोऽध्यायः।